अथ वेदोक्तं रात्रिसूक्तम् ॐ रात्र्यार्धचर्च सुप्तस्य कुशिकः सौवरो रात्रिवा भारद्वाजो ऋषि रात्रिदेवता गायत्री छन्दः देवीं माहात्म्यं पाठविनियोगः ॐ रात्रिवैक्यदायति पुरुत्रादेवक्षभिः विश्वा आदि श्रियो आदि और्वा प्रामर्तयो निवतो देव्युदुतः ज्योतिषा बाधते तमः निरुतसारं संस्कृतो शशं देव्ययति अपे दुहासते तमः सा नो अद्ययस्या वयं नितेयामन्न विक्ष्महि वृक्षेण वसतिं वया निग्रामासो अविक्षत निपद्वन्तो निपक्षिणः निशेयान सच्चिदर्तिनः यावयवृक्कं वृक्षं यवयस्तेन मूर्मये तथा नः सुतरा भव उपमा पेपिष्टमः प्रश्नं व्यक्तमस्तित उषरिष्णे व्यातये उपतेग इवाकरं रश्निवदुहितर्दिवः रात्रिस्तोत्रं न जिज्ञुषे।